प्रीत्यर्थम् सर्वेषां स्वस्थभक्तजनानां नानागोत्रोत्पन्नानां यस्य धर्मक्लेशकर्माभ्युत्थानवृत्तिपूर्वकर्मसंस्थाद्वारा चराचरकोटिप्राणिषु सद्भावनिश्वकल्याणसिद्ध्यर्थं भूसंरक्षणार्थं यमस्य गोत्रभस्य नागरगोत्रभस्य गोवर्धनेण्यादेशस्य श्रीराम्याः कौण्डिन्यगोत्रभस्य तावन्नादेशस्य सन्तानाम्याः कर्मण्डलगोत्रभस्य रविनामदेशस्य माधवीनाम्याः रमेश्वरनामदेशस्य अमुकगोत्रभस्य श्रीनिवासनामदेशस्य शिवगोत्रभस्य अरविन्दनामदेशस्य शोभाराम्याः शिवगोत्रभस्य कार्तिकनामदेशस्य सर्वमस्य शिवगोत्रभस्य प्रभुनामदेशस्य सर्वमस्य कौण्डिन्यगोत्रभस्य मङ्गलायरुनाम्याः अवन्द्रामदेशस्य सर्वमस्य भारद्वाजगोत्रभस्य सविनाराम्याः प्रणिपन्नादेशस्य सर्वमस्य शिवगोत्र शिवेश्वरधनगोत्रभस्य सन्तोषनामदेशस्य प्रशितनाम्याः पाण्डवगोत्रभस्य विठलविमानादेशस्य रेखाम्याः सर्वमस्य इन्दोलगोत्रभस्य नरेड्लराजरेड्डीनामदेशस्य विजयनाम्याः श्रीनिवासरेड्डीनामदेशस्य भजनानाम्याः प्रहर्षितरेड्डीनामदेशस्य नरेड्लरत्नमालानाम्याः सुभाषरेड्डीनाम्याः हरीशरेड्डीनामदेशस्य गोत्रभस्य उत्तरराजशेखरेड्डीनामदेशस्य शुभाराणिनाम्याः सितप्रज्ञानाम्याः नीराधिरेड्डीनामदेशस्य हेमदानाम्याः मैत्रेयगोत्रभस्य धनारूढवर्मनामदेशस्य सुरेशचन्द्रवर्मनामदेशस्य विजयलक्ष्मीनाम्याः सात्विकनाम्याः शिवाग्रनाम्याः मैत्रेयगोत्रभस्य धनारूढसतीशनामदेशस्य भीमानाम्याः साहिलेनाम्याः लक्ष्मीनाम्याः जमदग्निगोत्रोत्पन्नः सिद्धान्तनाम्याः शिवनगोत्रभस्य हरिण्यनाम्याः सुमन्तवर्मनामदेशस्य स्वामीनाम्याः मधुशक्तिगोत्रभस्य आनन्दनामदेशस्य प्रीतिनाम्याः वैष्णवनाम्याः अक्षयनाम्याः पुष्पमानाम्याः अक्षरशिवगोत्रभस्य गणेशनाम्यस्य तदश्रीनाम्याः भुवनेश्वरीनाम्याः विश्वरत्नाम्याः विश्वरत्नाम्यस्य भवनामदेशस्य एकलक्ष्मीनाम्याः आशस्वगोत्रभस्य मारुति प्रभाकरनामदेशस्य सर्वभस्य शाकारगोत्रभस्य शाकनारगोत्रभस्य श्रीनाद्रेणीनामदेशस्य मनोजानाम्याः मामधारगोत्रभस्य लक्ष्मीनारायणरेड्डीनामदेशस्य हेमोदीनाम्याः सतीशकुमारेड्डीनामदेशस्य रजनानाम्याः श्रेयनाम्याः प्रणवनामदेशस्य भगवानगोत्रभस्य मुरलीकृष्णारेड्डीनामदेशस्य पद्मलतानाम्याः विशालनामदेशस्य रम्यानाम्याः भारद्वाजगोत्रभस्य श्रीधरनामदेशस्य सुभाषिणीनाम्याः सतीशनामदेशस्य सन्तोषनामदेशस्य पसमणिगोत्रभस्य हरिनारायणनामदेशस्य सन्तोषनामदेशस्य गङ्गागोत्रभस्य भारयनामदेशस्य लक्ष्मीकुमारिणाम्याः चैतन्यकृष्णानामदेशस्य चैत्रिकानाम्याः स्नानगोत्रभस्य नानामदेशस्य नानासर्वस्य सर्वेषां समस्तभक्तजनानां क्षेमस्थैर्यधैर्यवीर्यवीर्य अभयमायारोग्येश्वर्याभिवृद्ध्यर्थं धर्मार्थकाममोक्ष चतुर्दर्भुषात्मसिद्ध्यर्थं श्रीमहादेवस्य भगवतः प्रपञ्चवाक्याभ्यन्तरविपूर्णस्य कनकाभिवैडूर्यभूमे सर्वप्रमाणिकमौक्तिकपुष्यनाथ सर्वेश्वरस्य अष्टैश्वर्यप्रदायस्य दैत्येनपत्रस्य शूलाध्यायिकारिणः ब्रह्मचक्रण्डस्य मानवधायकस्य श्रीसच्चिदानन्द ब्रह्मलोकचक्रो श्रीसत्तानन्दविग्रहस्य इन्द्रभानबलिमार्कण्डे नमोदमादि अनेकविश्वजयदेवस्य विघ्नेश्वरवीरभद्र षडारस्य गौरीमनोहारस्य श्रीभवाणी चन्द्रभारराजराजेश्वर षड्डीकराम्बिकजगदम्बादेवता सम्पूर्णमनुग्रहप्रसादकृपया सर्वेषां समस्तभक्तजनानां सकल सौख्य शांति अनुभव प्राप्ति भारा समस्त मंगल शुभ फलाप्त्यर्थम् आत्मनः श्रुति स्मृति पुराणोक्त शास्त्रोक्त पुण्य फल प्राप्त्यर्थम् निरन्तरैश्वर्यानन्द कल्याण परम्पराभिवृद्धि द्वारा सततम् सुखेन जीवन सिद्ध्यर्थम् विशेषतः भवानी शंकरवारदराजराजेश्वर
महेश्वरा तथा जा महाकाली महालक्ष्मी महासरस्वती त्रिशक्ति त्रिनात्मिक स्वरूपिणी चंडी परामृगा जगदम्बा महादुर्गा देवी ललिता परा भट्टारिका देवी संपूर्ण अनुग्रह प्रसादेन सकल मनोभीष्ट मन सिद्ध्यर्थं सर्वेषां समस्त भक्तजनानां सकल सौख्यशान्ति अनुभव प्राप्त्यर्थं विशेषतः सनातन धर्म संस्थापनार्थं गोपोषण गोसंरक्षणार्थं मंगलप्रद महाषडी देवी संपूर्ण अनुग्रह प्रसाद सिद्ध्यर्थं समस्त लोक संरक्षणार्थं धर्मक्लान्य धर्माभ्युत्थान कृति पूर्वक संस्थान द्वारा चराचरोणि प्राणिषु सद्भावन विश्व कल्याण सिद्ध्यर्थं यजमानस्य यजमान्याः समस्त सर्वेषां भक्तजनानां महाकाली महालक्ष्मी महासरस्वती त्रिशक्ति त्रिगुणात्मक स्वरूपे षड्जी परामृग देवी संपूर्ण अनुग्रह प्रभाय धनधान्य कनक स्तुवाहन पुत्रपौत्रादि अविच्छिन्न वंश सौभाग्य संतते वृद्ध्यर्थं सकल सौख्य अनुभव प्राप्ति द्वारा सकल शान्त्यर्थं आदिदैविक आदिभौतिक आध्यात्मिक त्रिविध तापोषण द्वारा सकल शान्त्यर्थं नाना गोत्रोत्पन्न नानामदेयस्य समस्त सर्वेषां भक्तजनानां मंगलप्रद जगदम्बा महाचंडी संपूर्ण अनुग्रह प्रसादेन धर्मकार्याभिवृद्ध्यर्थं समस्त मनोभीष्ट फल सिद्ध्यर्थं मासे मासे प्रयुक्त पौर्णमी तिथि अंगत्वेन ब्राह्मण अन्योन्य सहायेन यथाशक्ति सप्तशति पूज भर्वत तथा च आदित्यादिवग्रह देवत पूजन पूर्वक हवनाख्यम तत्तद्देवता हवनाख्यम होमाख्यम विशेषतः चंडी होमाख्यम कर्म करिष्यमास्तदन्तत्वेन निर्विघ्नता प्रारंभ समाप्त्यर्थं पृथ्वी कलश गौरी गणपति पूजनं च करिष्य इति संकल्प्य तदन्तत्वेन आदौ पृथ्वीमभ्यर्च्य अहेद्यौ पृथिवी च नैवं यज्ञं मे रक्षता पिबता साफे भवि